वैयाघ्रादन्यत् द्वैप वैयाघ्राद् अन्यत् इति सूत्रम् द्वैप वैयाघ्राद् अन्यत् तत्र एवमस्ति द्वीपिनः विकारः द्वैपम् इति अस्ति द्वीपिनः विकारः इत्युक्ते किमस्ति द्वीपः नाम किमस्ति द्वीपः द्वीपः नाम किमस्ति भो तस्य लेपर्ड इति इंग्लिश भाषायां वदति ऐलैंड चीता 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 लेपर्ड इति वदति खलु यस्य स्पोर्ट्स् भवन्ति शरीरे तादृश एक टाइगर नास्ति लेपर्ड इति चीता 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 किमिति चीता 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 सत्यं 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 द्वीपी द्वीपी इति चर्मणा दीपिनं हन्ति कुत्र कारकप्रकरणे चर्मणि दीपिनं हन्ति कारकप्रकरणे अस्ति तत्रैव द्वीपि द्वीपिन् इति तद् तस्य द्वीपिनः विकारः द्वैपम् द्वीपिनः विकारः इत्युक्ते विकारः इत्युक्ते अत्र त्वक् तस्य द्वीपिनः त्वक् चर्म चर्म द्वीपिनः चर्मणा वृद्धः यदा राजानः भवन्ति भो तेषां यथेष्टं धनमस्ति ते किं कर्तुं शक्नुवन्ति तादृशमपि आस्तरणं निर्माणं करोति किम् आस्तरणं द्वीपिनः विकारेण आस्तरणं करोति द्वैपम् इति वदति तस्य द्वैपम् द्वैपम् इत्युक्ते द्वीपिनः चर्म तेन परिवृतः रथः तर्हि किं भवति द्वैपः रथः इति द्वीपिनः विकारेण तेन चर्मणा द्वीपिनः चर्मणा परिवृतः रथः तेन परिवृतः द्वैपः द्वैपः तर्हि कथं भवति द्वीपिनः विकारः इति मूलशब्दः तत्र किं भवति द्वीपिन् इति शब्दः द्वीपिन् द्वीपिन् इति शब्दः द्वीपिन् द्वीपिन् द्वैप इत्येव द्वैपे द्वैपेन परिवृतः रथः रैट् एवं विग्रहवाक्यं द्वैपेन परिवृतः रथः द्वैपेन परिवृतः रथः द्वीपिन् शब्दात् द्वीपिन् इति मूलशब्दः द्वीपिन् शब्दात् तस्य विकारः इत्यर्थे प्राणिरजन्तादिभ्यो अन्य इति एकं सूत्रमस्ति किमस्ति प्राणिरजन्तादिभ्यो अन्य प्राणिरजन्तादिभ्यो अन्य इति सूत्रेण अन्य प्रत्ययः भवति द्वीपिन् इति शब्दात् तस्मात् पुनः द्वैप इति शब्दः भवति आदिवृद्धि इत्यादिकं भूत्वा द्वैप इति शब्दः भवति तर्हि तस्मात् द्वैप शब्दात् द्वैपेन परिवृतः इत्यर्थे द्वैप शब्दात् अन्य प्रत्ययः द्वैप शब्दात् अन्य प्रत्ययः ञकारः इत् आदिवृद्धि तु आदितः एव अस्ति तर्हि द्वैप द्वैप आ यस्येति च इति अकारलोपः द्वैप आ द्वैप इति रूपं भवति द्वैपः रथः द्वैपो रथः एवमेवं वैयाघ्रः एवमेवं वैयाघ्रः व्याघ्रस्य चर्म इत्यर्थे वैयाघ्र इति शब्दः एवमेवं व्याघ्र शब्दात् अन्य प्रत्ययो भूत्वा वैयाघ्र शब्दः भवति एतद् वयं पूर्वं पठितवन्तः न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच्
यदा वयं समासप्रकरणे पठितवन्तः आम् वैयाघ्रवत् इत्यादि उदाहरणानि वयं तत्र पठितवन्तः आम् इदानीम् अहं तस्य विवरणं न करोमि भवन्तः तद् पुनः स्मरणं करोतु न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इति ऐच् आगमः भवति एवं व्याघ्रशब्दात् वैयाघ्रशब्दः निष्पद्यते व्याघ्रशब्दात् तस्य विकारः इत्यर्थे अन्यप्रत्ययान्तः शब्दः वैयाघ्रः इत्युक्ते व्याघ्रचर्म इत्यर्थः वैयाघ्रशब्दस्य कः अर्थः व्याघ्रचर्म तर्हि वैयाघ्रेण परिवृतः रथः वैयाघ्रेण परिवृतः रथः इत्यर्थे वैयाघ्रेण परिवृतः रथः इत्यर्थे किं भवति वैयाघ्रशब्दात् अन्यप्रत्ययः भूत्वा वैयाघ्रः इति भवति वैयाघ्रात् अन्यम् इति कौमारापूर्ववचने इति अग्रिमं सूत्रम् कौमारापूर्ववचने इति अग्रिमं सूत्रम् कौमार इति अविभक्तिको निर्देशः अत्र सूत्रे अनुवृत्ति तद्धिताः अनुवृत्ति नास्ति अधिकारः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च निपादार्थम् इदं सूत्रं निपातः क्रियते निपातार्थम् इदं निपार्थं निपातसूत्रं निपातं करोतु कौमार इति अविभक्तिको निर्देशः अर्थात् तत्र लुप्तविभक्तिकः अस्ति इत्यर्थः कौमारशब्दः इदानीं परिवृतो रथः इत्यस्य निवृत्तिः अभवत् तद् द्वित्रिसूत्राणि परिवृतः रथः तदनन्तरं पाण्डुकम्बलादिनिः द्वैपवैयाघ्रादन्य इति सूत्रत्रयं परिवृतो रथः इत्यर्थे आसीत् पूर्वं दृष्टं साम इति आसीत् ततः पूर्वं तेन रक्तं नक्षत्रवाची आसीत् ततः पूर्वं दृष्टं साम आसीत् स्मरतु विषयान्तरं गच्छति अत्र एवमेवमेवं भिन्नभिन्नविषयाः भवन्ति अत्र प्रथमं तेन रक्तं रागात् तदनन्तरं पुनः नक्षत्रेण लुप् तदनन्तरं पुनः दृष्टं साम तदनन्तरम् इदानीं परिवृतः रथः इदानीम् अपरविषयः आगतः कौमारापूर्ववचने इति कौमार इति अविभक्तिको निर्देशः अपूर्वत्वे निपातनमिदम् इति तत्र कौमारशब्दः लुप्तप्रथमः अस्ति कौमारशब्दः लुप्तप्रथमान्तशब्दः कौमारः इति स्वीकरणीयः कौमारः इति स्वीकरणीयः कौमार अपूर्ववचने इति द्विपदं सूत्रं कौमारशब्दस्य प्रथमा विभक्ति स्वीकर्तव्या कौमारः इति अपूर्ववचने इति तत्र किमस्ति अपूर्ववचने इति अर्थद्योतकम् अस्ति अपूर्ववचनम् अपूर्वत्वे निपातनमिदम् इति तत्र एवमस्ति अपूर्वत्वं नाम किमस्ति यस्य पाणिग्रहणं न जातं सा अपूर्वत्वम् इति अर्थः तत्र अपूर्वत्वस्य अर्थः स अपूर्वपतिं कुमारीम् इति अपूर्वती इति यस्याः पूर्वं विवाहः न जातः इति अपूर्ववचनं न पूर्वः पतिः यस्याः न पूर्वः पतिः यस्याः सा इति अपूर्वपतिः तदेव अपूर्वत्वम् अत्र अपूर्वत्वं नाम न पूर्वः पतिः यस्याः सा अपूर्वपतिः तां कुमारीम् उपयतवान् पतिः इत्यर्थे द्वितीयान्तात् कुमारी शब्दात्
अण् स्यात् इति एकः अर्थः। कथमस्ति? न पूर्वः पतिः यस्याः सा अपूर्वपतिः तां कुमारीम् उपयतवान् विवाहं कृतवान् पतिः इत्यर्थे कुमारीम् इति द्वितीयान्तात् कुमारी शब्दात् अण् इति एकः अर्थः। तर्हि कौमारः इति रूपं भवति तत्र। तदेव अपूर्वपतिं कुमारीं पतिः उपपन्नः इत्यर्थे कौमारः इति शब्दः निष्पाद्यते। निपातनं करोति, निष्पादनं न, निपातयति। अपरमपि अर्थः अस्ति, तदपि अस्ति तत्र। पश्यतु, कुमारी अपूर्वं पतिम् उपपन्ना इत्यर्थे कुमारी कं प्राप्तवती? अपूर्वं पतिम् उपपन्ना इत्यर्थे। अत्र स्त्रीलिङ्गे अस्ति, कुमारी प्राप्ता। पूर्वं तु कुमारविषयः आसीत्। कुमारी अपूर्वं पतिम् उपपन्ना इत्यर्थे प्रथमान्तात् कुमारी शब्दात् अण् स्यात् इत्यन्यः अर्थः इति एवम् उदाहरणद्वयमस्ति। अहमेवं पश्यामि इदानीम् एतस्य विवरणं किञ्चित् अत्र अर्धे अहं समापयामि। एतस्य विवरणार्थं किञ्चित् इतोपि किञ्चित् तत्र विवरणम् आवश्यकमस्ति। तदहम् इदानीं श्वः एतस्य सूत्रस्य उदाहरणेन सह वयम् आरम्भं कुर्मः। अहं पूर्वमेव सूचितवान् आसम् अद्य किञ्चित् शीघ्रम् एतत् करणीयम्। एतत् सूत्रं वयं श्वः पुनरेकवारम् आरम्भं कुर्मः। निरञ्जन्।